ॐ त्रिस्थलराजगणपतये नमो नमः। हरिः ॐ पूर्णाहुतिम् उत्तमां जुहोति सर्वं वै पूर्णाहुतिं सर्वमेवाप्नोति यतोऽयं वै पूर्णाहुतिः अश्वमेवे प्रतिष्ठते। पूर्णमदे पूर्णमिदं पूर्णात् पूर्णमुच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्ति शान्तिः। योपां पुष्पं वेदा पुष्पवान् प्रजवान् पशुवान् भवति। चन्द्रमा वा अवां पुष्पां पुष्पवान् प्रजवान् पशुवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। अग्निर्वामवामायतनम् आयतनवान् भवति। योगायतनं वेदाम् आयतनवान् भवति। आहो वामवेदायतनम् आयतनवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। वायुवामवामायतनम् आयतनवान् भवति। यो वायुरायतनं वेदाम् आयतनवान् भवति। आहो वैरुवायतनम् आयतनवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। आसो वैध्रुवामायतनम् आयतनवान् भवति। यो मोक्षोध्रुवामायतनं वेदाम् आयतनवान् भवति। आहो वैमुष्टतमाम् आयतनम् आयतनवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। चन्द्रमामवामायतनम् आयतनवान् भवति। यश्चन्द्रक्षमवामायतनं वेदाम् आयतनवान् भवति। आभो वै चन्द्रत्वमवामायतनम् आयतनवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। नक्षत्राणि मवामायतनम् आयतनवान् भवति। यो नक्षत्रामवामायतनं वेदाम् आयतनवान् भवति। आभो वै नक्षत्राणामवामायतनम् आयतनवान् भवति। एवं वेदां योपामायतनं वेदाम् आयतनवान् भवति। प्रजानन्दमवामायतनम् आयतनवान् भवति। ये पृथ्व्यश्च यातनं वेदाम् आयतनवान् भवति।